अस्य श्री हनुमत् कवच स्तोत्र मन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः श्रीमहावीरो हनुमान् देवता रुद्रात्मज इति बीजं अञ्जनी सुनुरिति शक्तिः ॐ ह्रैं ह्रीं ह्रौं इति कवचं ॐ स्वाहा इति कीलकं मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। अथन्यासः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रीं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ हृदयादिन्यासः। अञ्जनीसूनवे हृदयाय नमः। ॐ रुद्रमूर्तये नमः शिरसे स्वाहा। ॐ वातात्मजाय नमः शिखायै वषट्। ॐ राम भक्तिरताय नमः कवचाय हुं। ॐ वज्रदेहाय नमः नेत्रत्रयाय वषटा। ॐ ब्रह्मास्त्र निवारणाय नमः अस्त्राय फट। ॐ रामदूताय विद्महे कपिराजाय धीमहि तन्नो हनुमान् प्रचोदयात्। ॐ हुं फट् इति दिग्बन्धः। अथ ध्यानो। ॐ ध्यायेत् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानौ रुचां सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् उद्यमार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थं मौञ्जीयज्ञोपवीताभरणरुचिशिखा शोभितं कुण्डलाढ्यं भक्तानामिष्टदं तं प्रणतमुनिजनो वेदनाथप्रमोदं ध्यायेद्देवं विधेयं प्लवगकुलपतिं गोष्पदिं भूतवार्धिम्। ॐ वज्राङ्गं पिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्धकर्मकुशलं पारावारपराक्रमं वामहस्ते महावृक्षं दशास्य करखण्डनौ उद्यद्दक्षिणदोर्दण्डौ हं हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्त्यं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजेत्। उद्यदादित्यसङ्काश मुदार भुजविक्रमो कन्दर्पकोटिलावण्यो सर्वविद्याविशारदो श्रीरामहृदयानन्दो भक्तकल्पमहीरुहं अभयं वरदं दोर्भ्यां कलये मारुतात्मजो। अपराजित नमस्तेस्तु नमस्ते रामपूजित प्रस्थानं च करिष्यामि सिद्धिर्भवतु मे सदा सिद्धिर्भवतु मे सदा। यो वारानिधिमल्पपल्लवमिव लङ्घ्य प्रतापान्वितो वैदेही घनशोकतापहरणो वैकुण्ठतत्त्वप्रियः। अक्षाद्युर्जितराक्षसेश्वर महादर्पापहारीरण।